इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्रमोदी प्रोक्तवान् यत् कोविड संकटम् अधुनापि न समाप्तम्। स अस्मात् सुरक्षायै सतर्कता पालनस्य आवश्यकतां सबलं कृतवान्। प्रधानमन्त्री प्रोक्तवान् यत् भारतवासिभ्य गर्वस्य विषयोऽयं यत् देशे 96% वयस्केभ्य सूच्यौषधानि प्रदत्तानि। केन्द्रीय संसत् जम्मू कश्मीरे चेनाब नद्यां 45,000,000,000,000 रूप्यकाणां 44,500,000 किलोवाट मितां जलविद्युत परियोजनां अधिकृत्य स्वीकृतिं प्रदत्तवान्। तमिलनाडु राज्ये अद्य प्रातः विद्युत दुर्घटनायां 11 जनाः मृत्युमुपगताः। केन्द्र सर्वकारः केन्द्रीय विद्यालयेषु आगामि सत्रे प्रवेशस्य दिशानिर्देशानुसारं सांसदेभ्य आरक्षितानि प्रवेशपदानि निरस्तीकृतवान्। अपि च विश्वबैंकेन श्रीलंकायै आवश्यक वस्तूनां आयातार्थं 600 कोटि डॉलर राशेः साहाय्य प्रदानं स्वीकृतमस्ति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। इदानीं वार्ता विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी प्रोक्तवान् यत् कोविड संकटम् अधुनापि न समाप्तम्। स अस्मात् सुरक्षायै सतर्कता पालनस्य आवश्यकतां सबलं कृतवान्। देशे कोविड स्थितिमधिकृत्य राज्याणां मुख्यमन्त्रिभिः सह दृश्य संवाद माध्यमेन जायमानायां वार्तायां श्रीमोदी प्रोक्तवान् यत् यूरोपीय देशेषु दृश्यते यत् ओमिक्रॉन संक्रमणं द्रुतगत्या प्रवर्तते। श्रीमोदी प्रोक्तवान् यत् संक्रमणावरुद्धं पूर्वं प्राथमिकता आसीत् सैव अद्यापि भवितव्या। सः प्रोक्तवान् यत् सर्वेभ्यः सुपात्र बालकेभ्यः शीघ्रातिशीघ्रं सूच्यौषधि प्रदानं स्यात्। एतदर्थं विशिष्टाभियानस्य संचालनम् आवश्यकम् अस्ति। प्रधानमन्त्री प्रोक्तवान् यत् भारतवासिभ्यः गर्वस्य विषयोऽयं यत् देशे 96% वयस्केभ्यः सूच्यौषधानि प्रदत्तानि। श्रीमोदी सार्वजनिकस्थलेषु कोविड उपचार व्यवहारं वर्धितुम् आवश्यकतां सबलं कृतवान्। सहैव चिकित्सा सौविध्यानि विकसितुम् आह्वानं कृतवान्। श्रीमोदी प्रोक्तवान् यत् कोविडं विरुध्य केन्द्रसर्वकारः राज्यसर्वकाराः च सम्मिल्य कार्यं कृतवन्तः। प्रधानमन्त्री नरेन्द्रमोदी प्रोक्तवान् यत् फिजी भारतयोर्मध्ये सम्बन्धाः मानवसेवाधारिताः सन्ति। फिजीदेशे अद्य श्री श्री सत्यसाई संजीवनी चिकित्सालयस्य उद्घाटनावसरे दृश्यसंवाद माध्यमेन सम्बोधयन् प्रधानमन्त्री प्रोक्तवान् यत् भारतेन फिजीदेशस्य सामाजिकार्थिकेष् विकासकार्येष् योगदानम् अयच्छत्। अस्य चिकित्सालयस्य उद्घाटनं द्वयोर्देशयोर्मध्ये प्रबलसम्बन्धानां प्रतीकम् अस्ति। चिल्ड्रन हार्ट चिकित्सालयः न केवलं फिजी देशे अपितु सम्पूर्णे दक्षिण प्रशान्त क्षेत्रे अनन्यतमः चिकित्सालयः अस्ति। प्रधानमन्त्री ब्रह्मलीनाय श्री सत्यसाई बाबा इत्यस्मै नमांसि ज्ञापितवान्। अस्मिन् अवसरे प्रधानमन्त्री फिजी देशस्य प्रधानमन्त्रिणे फ्रैंक बेनी मारामा इत्यस्मै तस्य जन्मदिवसोत्सवे वर्धापनानि प्रदत्तवान्। केन्द्रीय संसत् जम्मू कश्मीरे चेनाब नद्यां 45,000,000,000 रूप्यकाणां 44,500,000 किलोवाट मितां जलविद्युत परियोजनाम् अधिकृत्य स्वीकृतिं प्रदत्तवान्। अनया परियोजनया 75,000,000,000 विद्युदुर्जा प्राप्स्यते। सहैव अनया योजनया 27,000,000 जनाः आजीविकां लप्स्यन्ते। तमिलनाडु राज्ये अद्य प्रातः विद्युत दुर्घटनायां 11 जनाः मृत्युमुपगताः। एयं दुर्घटना तंजावुर जनपदस्य कालीमेडु क्षेत्रे तदानीं जाता यदा अपार देवालयस्य एकं कारयानम् उच्चक्षमतायाः विद्युतवाहिन्याः सम्पर्के आगतम्। इदं कारयानं देवालयात् प्रवर्तमानायां रथयात्रां सम्मिलितम् आसीत्। अधिकारिभिः प्रोक्तं यत् व्रणितानां उपचारं तंजावुर गवर्नमेंट मेडिकल कॉलेज हॉस्पिटल इत्यस्मिन् चिकित्सालये प्रवर्तते। मुख्यमंत्री एमके स्टालिनः अद्य प्रातः राज्य विधानसभायां अस्याः दुर्घटनायाः विषये सूचनां प्रदत्तवान्।
श्री स्टालिनः मृतकानां परिवारेभ्यः 5 लक्ष रूप्यकाणां साहाय्यराशिं समुद्घोषितवान्। राज्यस्य शिक्षामन्त्री अम्बिलमहेश पोयामोझी, जनप्रतिनिधिनः च पीडितेभ्यः साहाय्यं प्रदातुं क्षेत्रस्यावलोकनं कुर्वन्तः सन्ति। अस्मिन् मध्ये राज्य विधानसभायां दुर्घटनायां मृत्युमुपगतेभ्यः जनेभ्यः श्रद्धांजलिः प्रदत्तः। संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषतन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रसर्वकारः केन्द्रीयविद्यालयेषु आगामिसत्रे प्रवेशस्य दिशानिर्देशानुसारं सांसदेभ्यः आरक्षितानि प्रवेशपदानि निरस्तीकृतवान्। केन्द्रीयविद्यालयसंगठनस्य सांसदारक्षितै प्रवेशपदै सह प्रवेशाय विशिष्टप्रावधानानि अग्रिमादेशं यावत् स्थगनादेशस्य सप्ताहानन्तरं केन्द्रसर्वकारेण आदेशोऽयं पारितः। ध्यानास्पदं वर्तते यत् केन्द्रीय विद्यालय प्रवेश विशेषाधिकार योजनान्तर्गतं एकः संसद सदस्यः नवमकक्षायां प्रवेशाय स्वनिर्वाचन क्षेत्रात् अधिकतम 10 छात्रेभ्यः प्रवेशाय आवेदनं कर्तुं शक्नोति स्म। विश्वबैंकेन श्रीलंकायै आवश्यक वस्तूनां आयातार्थं 600 कोटि डॉलर राशेः साहाय्य प्रदानं स्वीकृतम्। श्रीलंकायाः प्रधानमन्त्रिणः सूचना विभागेन प्रोक्तं यत् वर्ल्ड बैंकेन शीघ्रमेव 400 कोटि डॉलर राशिः प्रदास्यते। ध्यातव्यं यत् श्रीलंका स्वतन्त्रतानन्तरं गभीरार्थिक संकटापन्नं वर्तते। किसान भागीदारी प्राथमिकता हमारी इति अभियानान्तर्गतं देशे शस्य सुरक्षा पाठशालायाः आयोजनं करिष्यते। अयम् अभियानः स्वतन्त्रतायाः अमृतमहोत्सवस्यान्तर्गतं 25तः 30 दिनांकं यावत् चाल्यते। कृषिमन्त्री नरेन्द्रसिंहतोमरः अद्य शस्य सुरक्षा पाठशालामधिकृत्य राष्ट्रियस्तरे विशिष्टकार्यक्रमस्य आध्यक्ष्यं करिष्यति। सः देशस्य 1 लक्ष स्थलेभ्यः सेवाकेन्द्रसमन्वित विशिष्ट शस्य सुरक्षा पाठशालायाः माध्यमेन कृषकैः सह सम्पर्कं साधयिष्यति। उपराष्ट्रपति एम वेंकैया नायडू अद्य आन्ध्रप्रदेशस्य नेल्लोर जनपदे आकाशवाणी एफएम केन्द्रे 10 किलोवाट मितायाः क्षमतायाः 6 मीटर मितस्योच्च प्रसारकस्योद्घाटनं कृतवान्। अस्मिन् अवसरे सः पत्रकाराणाम् आह्वानं कृतवान् यत् ते नैतिक पत्रकारितायाः सिद्धान्तान् पालयेयुः अपि च वार्तानां संकलने स्वकर्तव्यानां पालनं कुर्युः। आकाशवाण्याः प्रसारणकेन्द्रं सम्प्राप्य श्रीनायडुः सजीव प्रसारणमाध्यमेन विशिष्ट भाषणम् अयच्छत् अपि च एफएम प्रसारकं नेल्लोरवासिभ्यः समर्पितवान्। सः प्रसन्नतां व्यक्तं कुर्वन् प्रोक्तवान् यत् यदा अहं सूचना प्रसारणमन्त्री आसम् तदा अस्य केन्द्रस्य शिलान्यासं कृतवान्। अद्य अस्मात् केन्द्रात् कार्यक्रमाणां प्रसारणं भवति। अनन्तरं आयोजित सभां सम्बोधयन् श्रीनायडू प्रोक्तवान् यत् लोकतन्त्रे स्वतन्त्र पत्रकारिता आवश्यकी। अस्मिन् सन्दर्भे सः प्रोक्तवान् यत् राष्ट्रस्य विकासे पत्रकारितायाः प्रसारणतन्त्रस्य च महत्वपूर्ण भूमिका भवति। उपराष्ट्रपति इदमपि प्रोक्तवान् यत् विभिन्न पक्षान् अधिकृत्य जनान् शिक्षयितुम् आकाशवाण्याः महत्वपूर्ण भूमिका अस्ति। भारते साम्प्रतं यावत् 19,88,100 कोटितोऽपि अधिकेभ्यः लाभार्थिभ्यः कोरोना सूच्यौषधं प्रदत्तम्। स्वास्थ्य मन्त्रालयस्य अनुसारं मार्च मासस्य 16 दिनांकतः 12 वर्षतः 14 वर्षीयेभ्यः किशोरेभ्यः अपि सूच्यौषध प्रदान प्रक्रिया समारब्धा। विगतासु 24 होरासु देशे 97,000+1,20,00,000 जनाः कोविड सूच्यौषधं प्राप्तवन्तः। समानावधौ एव 29,000+ जनाः स्वास्थ्यलाभं प्राप्तवन्तः। स्वास्थ्यलाभमितिः च 98.75% मिता अस्ति इति वार्ताः।